ॐ महालक्ष्म्यै नमः। ॐ श्री अव्यायै नमः। ॐ श्री अच्युतायै नमः। ॐ श्री अंशुभालिन्यै नमः। ॐ श्री अपर्णायै नमः। ॐ श्री अमृतावहायै नमः। ॐ श्री अनुमत्यै नमः। ॐ श्री आदित्यवर्णायै नमः। ॐ श्री अरुणावत्यै नमः। ॐ श्री कष्टगम्यायै नमः। ॐ श्री कलङ्करहितायै नमः। ॐ श्री कलावत्यै नमः। ॐ श्री कामधेन्वे नमः। ॐ श्री गम्भीरायै नमः। ॐ श्री गरुडासनायै नमः। ॐ श्री जगत्प्रियायै नमः। ॐ श्री धनेश्वर्यै नमः। ॐ श्री घोरदुर्गतिनाशिन्यै नमः। ॐ श्री दैत्यदानवमर्दिन्यै नमः। ॐ श्री खगवाहनायै नमः। ॐ श्री जगत्प्रियायै नमः। ॐ श्री दारिद्र्यदुःखसमन्यै नमः। ॐ श्री त्रिगुणायै नमः। ॐ श्री त्रैलोक्यसुन्दर्यै नमः। ॐ श्री त्रैलोक्यहोह्यै नमः। ॐ श्री दयामत्यै नमः। ॐ श्री धर्मकामार्थमोक्षदायै नमः। ॐ श्री धनदायै नमः। ॐ श्री धनलक्ष्मीनायै नमः। ॐ श्री पावनायै नमः। ॐ श्री प्राणदायै नमः। ॐ श्री पद्मायै नमः। ॐ श्री प्रकृत्यै नमः। ॐ श्री परमानन्दरूपिण्यै नमः। ॐ श्री पावन्यै नमः। ॐ श्री प्रत्यक्षलक्ष्म्यै नमः। ॐ श्री पद्ममालाविभूषितायै नमः। ॐ श्री ब्रह्माण्डवासिन्यै नमः। ॐ श्री भक्तवत्सलायै नमः। ॐ श्री भयनाशनायै नमः। ॐ श्री नित्यशुद्धायै नमः। ॐ श्री निरामयायै नमः। ॐ श्री निरञ्जायै नमः। ॐ श्री नित्यपुष्टायै नमः। ॐ श्री ब्रह्मवन्दितायै नमः। ॐ श्री धनुर्लक्ष्म्यै नमः। ॐ श्री पुष्टिकर्यै नमः। ॐ श्री महाविभवभूषणायै नमः। ॐ श्री माधवप्रियायै नमः। ॐ श्री मातृकायै नमः। ॐ श्री वरीश्वरायै नमः। ॐ श्री ब्रह्मसंहितायै नमः। ॐ श्री मधुमत्यै नमः। ॐ श्री मूलप्रकृतये नमः। ॐ श्री भानुमत्यै नमः। ॐ श्री सर्वास्त्रसुधारिण्यै नमः। ॐ श्री सुरसुन्दर्यै नमः। ॐ श्री चारुहासिने नमः। ॐ श्री हिमशैलेन्द्रशङ्कायै नमः। ॐ श्री गजेन्द्रवाहनायै नमः। ॐ श्री सर्वागयोनये नमः। ॐ श्री सम्प्रधानेश्वर्यै नमः। ॐ श्री विष्णुवक्षस्थलगतायै नमः। ॐ श्री वास्तुदेवतायै नमः। ॐ श्री मणिभूषितायै नमः। ॐ श्री रसनाप्राणदायित्यै नमः। ॐ श्री तेजोलक्ष्म्यै नमः। ॐ श्री सुखोदयाय नमः। ॐ श्री सौम्यरूपायै नमः। ॐ श्री सर्वार्थसाधनकर्यै नमः। ॐ श्री सम्पूर्णमण्डलायै नमः। ॐ श्री शङ्खप्रधासनस्थितायै नमः। ॐ श्री सिद्धसेवितायै नमः। ॐ श्री हिरण्यगर्भायै नमः। ॐ श्री सर्वमङ्गलमाङ्गल्ये नमः। ॐ श्री सत्यसङ्कल्पायै नमः। ॐ श्री शुभाकरायै नमः। ॐ श्री सुरेन्द्रनियमितायै नमः। ॐ श्री दुर्लभायै नमः। ॐ श्री शुभमङ्गलायै नमः। ॐ श्री व्योममध्यस्थायै नमः। ॐ श्री वसुमत्यै नमः। ॐ श्री विजयायै नमः। ॐ श्री वागीश्वर्यै नमः। ॐ श्री विश्वरूपायै नमः। ॐ श्री व्योमवारण्यै नमः। ॐ श्री विष्णुवल्लभायै नमः। ॐ श्री विन्ध्यवासिन्यै नमः। ॐ श्री सर्वमङ्गलायै नमः। ॐ श्री सर्वकामप्रदायै नमः। ॐ श्री सुवर्णकमलासनायै नमः। ॐ श्री सुखसौभाग्यसिद्धिदायै नमः। ॐ श्री सर्वाभिलाषपूर्णेच्छायै नमः। ॐ श्री शुद्धये नमः। ॐ श्री सर्वव्यापिने नमः। ॐ श्री सनातनाय नमः। ॐ श्री स्वरूपाय नमः। ॐ श्री स्वर्गाय नमः। ॐ श्री शाश्वत्यै नमः। ॐ श्री सुप्रतिष्ठायै। नमः। ॐ श्री सर्वभूतमहेश्वर्यै नमः। ॐ श्री सम्पूर्णायै नमः। ॐ श्री सुरासुरवरप्रदायै नमः। ॐ श्री यशस्कर्यै नमः। ॐ श्री योगमायायै नमः। ॐ श्री योगेश्वरी प्रियायै नमः। ॐ श्री सर्वतोभद्रायै नमः। ॐ श्री सौम्यायै नमः। ॐ महालक्ष्म्यै नमः। ॐ श्री अव्यायै नमः। ॐ श्री अच्युतायै नमः। ॐ श्री अंशुभालिन्यै नमः। ॐ श्री अपर्णायै नमः। ॐ श्री अमृतावहायै नमः। ॐ श्री अनुमत्यै नमः। ॐ श्री आदित्यवर्णायै नमः। ॐ श्री अरुणावत्यै नमः। ॐ श्री कष्टगम्यायै नमः। ॐ श्री कलङ्करहितायै नमः। ॐ श्री कलावत्यै नमः। ॐ श्री कामधेन्वे नमः। ॐ श्री गम्भीरायै नमः। ॐ श्री गरुडासनायै नमः। ॐ श्री जगत्प्रियायै नमः। ॐ श्री धनेश्वर्यै नमः। ॐ श्री घोरदुर्गतिनाशिन्यै नमः। ॐ श्री दैत्यदानवमर्दिन्यै नमः। ॐ श्री खगवाहनायै नमः। ॐ श्री जगत्प्रियायै नमः। ॐ श्री दारिद्र्यदुःखशमन्यै नमः। ॐ श्री त्रिगुणायै नमः। ॐ श्री त्रैलोक्यसुन्दर्यै नमः। ॐ श्री त्रैलोक्यहोह्यै नमः। ॐ श्री दयामत्यै नमः। ॐ श्री धर्मकामार्थमोक्षदायै नमः। ॐ श्री धनदायै नमः। ॐ श्री धनलक्ष्मीनायै नमः। ॐ श्री पावनायै नमः। ॐ श्री प्राणदायै नमः। ॐ श्री पद्मायै नमः। ॐ श्री प्रकृत्यै नमः। ॐ श्री परमानन्दरूपिण्यै नमः। ॐ श्री पावन्यै नमः। ॐ श्री प्रत्यक्षलक्ष्म्यै नमः। ॐ श्री पद्ममालाविभूषितायै नमः। ॐ श्री ब्रह्माण्डवासिन्यै नमः। ॐ श्री भक्तवत्सलायै नमः। ॐ श्री भयनाशनायै नमः। ॐ श्री नित्यशुद्धायै नमः। ॐ श्री निरामयायै नमः। ॐ श्री निरञ्जायै नमः। ॐ श्री नित्यपुष्टायै नमः। ॐ श्री ब्रह्मवन्दितायै नमः। ॐ श्री धनुर्लक्ष्म्यै नमः। ॐ श्री पुष्टिकर्यै नमः। ॐ श्री महाविभवभूषणायै नमः। ॐ श्री माधवप्रियायै नमः। ॐ श्री मातृकायै नमः। ॐ श्री वरीश्वरायै नमः। ॐ श्री ब्रह्मसंहितायै नमः। ॐ श्री मधुमत्यै नमः। ॐ श्री मूलप्रकृतये नमः। ॐ श्री भानुमत्यै नमः। ॐ श्री सर्वास्त्रसुधारिण्यै नमः। ॐ श्री सुरसुन्दर्यै नमः। ॐ श्री चारुहासिने नमः। ॐ श्री हिमशैलेन्द्रशङ्कायै नमः। ॐ श्री गजेन्द्रवाहनायै नमः। ॐ श्री सर्वागयोनये नमः। ॐ श्री सम्प्रधानेश्वर्यै नमः। ॐ श्री विष्णुवक्षस्थलगतायै नमः। ॐ श्री वास्तुदेवतायै नमः। ॐ श्री मणिभूषितायै नमः। ॐ श्री रसनाप्राणदायित्यै नमः। ॐ श्री तेजोलक्ष्म्यै नमः। ॐ श्री सुखोदयाय नमः। ॐ श्री सौम्यरूपायै नमः। ॐ श्री सर्वार्थसाधनकर्यै नमः। ॐ श्री सम्पूर्णमण्डलायै नमः। ॐ श्री शङ्खप्रधासनस्थितायै नमः। ॐ श्री सिद्धसेवितायै नमः। ॐ श्री हिरण्यगर्भायै नमः। ॐ श्री सर्वमङ्गलमाङ्गल्ये नमः। ॐ श्री सत्यसङ्कल्पायै नमः। ॐ श्री शुभाकरायै नमः। ॐ श्री सुरेन्द्रनियमितायै नमः। ॐ श्री दुर्लभायै नमः। ॐ श्री शुभमङ्गलायै नमः। ॐ श्री व्योममध्यस्थायै नमः। ॐ श्री वसुमत्यै नमः। ॐ श्री विजयायै नमः। ॐ श्री वागीश्वर्यै नमः। ॐ श्री विश्वरूपायै नमः। ॐ श्री व्योमवारण्यै नमः। ॐ श्री विष्णुवल्लभायै नमः। ॐ श्री विन्ध्यवासिन्यै नमः। ॐ श्री सर्वमङ्गलायै नमः। ॐ श्री सर्वकामप्रदायै नमः। ॐ श्री सुवर्णकमलासनायै नमः। ॐ श्री सुखसौभाग्यसिद्धिदायै नमः। ॐ श्री सर्वाभिलाषपूर्णेच्छायै नमः। ॐ श्री शुद्धये नमः। ॐ श्री सर्वव्यापिने नमः। ॐ श्री सनातनाय नमः। ॐ श्री स्वरूपाय नमः। ॐ श्री स्वर्गाय नमः। ॐ श्री शाश्वत्यै नमः। ॐ श्री सुप्रतिष्ठायै नमः। ॐ श्री सर्वभूतमहेश्वर्यै नमः। ॐ श्री सम्पूर्णाय नमः। ॐ श्री सुरासुरवरप्रदायै नमः। ॐ श्री यशस्कर्यै नमः। ॐ श्री योगमायायै नमः। ॐ श्री योगेश्वरी प्रियायै नमः। ॐ श्री सर्वतोभद्रायै नमः। ॐ श्री सौम्यायै नमः। ॐ महालक्ष्म्यै नमः। ॐ श्री अव्यायै नमः। ॐ श्री अच्युतायै नमः। ॐ श्री अंशुभालिन्यै नमः। ॐ श्री अपर्णायै नमः। ॐ श्री अमृतावहायै नमः। ॐ श्री अनुमत्यै नमः। ॐ श्री आदित्यवर्णायै नमः। ॐ श्री अरुणावत्यै नमः। ॐ श्री कष्टगम्यायै नमः। ॐ श्री कलङ्करहितायै नमः। ॐ श्री कलावत्यै नमः। ॐ श्री कामधेन्वे नमः। ॐ श्री गम्भीरायै नमः। ॐ श्री गरुणासनायै नमः। ॐ श्री जगत्प्रियायै नमः। ॐ श्री धनेश्वर्यै नमः। ॐ श्री घोरदुर्गतिनाशिन्यै नमः। ॐ श्री दैत्यदानवमर्दिन्यै नमः। ॐ श्री खगवाहनायै नमः। ॐ श्री जगत्प्रियायै नमः। ॐ श्री दारिद्र्यदुःखसमन्यै नमः। ॐ श्री त्रिगुणायै नमः। ॐ श्री त्रैलोक्यसुन्दर्यै नमः। ॐ श्री त्रैलोक्यहोह्यै नमः। ॐ श्री दयामत्यै नमः। ॐ श्री धर्मकामार्थमोक्षदायै नमः। ॐ श्री धनदायै नमः। ॐ श्री धनलक्ष्मीनायै नमः। ॐ श्री पावनायै नमः। ॐ श्री प्राणदायै नमः। ॐ श्री पद्मायै नमः। ॐ श्री प्रकृत्यै नमः। ॐ श्री परमानन्दरूपिण्यै नमः। ॐ श्री पावन्यै नमः। ॐ श्री प्रत्यक्षलक्ष्म्यै नमः। ॐ श्री पद्ममालाविभूषितायै नमः। ॐ श्री ब्रह्माण्डवासिन्यै नमः। ॐ श्री भक्तवत्सलायै नमः। ॐ श्री भयनाशनायै नमः। ॐ श्री नित्यशुद्धायै नमः। ॐ श्री निरामयायै नमः। ॐ श्री निरञ्जायै नमः। ॐ श्री नित्यपुष्टायै नमः। ॐ श्री ब्रह्मवन्दितायै नमः। ॐ श्री धनुर्लक्ष्म्यै नमः। ॐ श्री पुष्टिकर्यै नमः। ॐ श्री महाविभवभूषणायै नमः। ॐ श्री माधवप्रियायै नमः। ॐ श्री मातृकायै नमः। ॐ श्री वरीश्वरायै नमः। ॐ श्री ब्रह्मसंहितायै नमः। ॐ श्री मधुमत्यै नमः। ॐ श्री मूलप्रकृतये नमः। ॐ श्री भानुमत्यै नमः। ॐ श्री सर्वास्त्रसुधारिण्यै नमः। ॐ श्री सुरसुन्दर्यै नमः। ॐ श्री चारुहासिने नमः। ॐ श्री हिमशैलेन्द्रशङ्कायै नमः। ॐ श्री गजेन्द्रवाहनायै नमः। ॐ श्री सर्वागयोनये नमः। ॐ श्री सम्प्रधानेश्वर्यै नमः। ॐ श्री विष्णुवक्षस्थलगतायै नमः। ॐ श्री वास्तुदेवतायै नमः। ॐ श्री मणिभूषितायै नमः। ॐ श्री रसनाप्राणदायित्यै नमः। ॐ श्री तेजोलक्ष्म्यै नमः। ॐ श्री सुखोदयाय नमः। ॐ श्री सौम्यरूपायै नमः। ॐ श्री सर्वार्थसाधनकर्यै नमः। ॐ श्री सम्पूर्णमण्डलायै नमः। ॐ श्री शङ्खवृद्धासनस्थितायै नमः। ॐ श्री सिद्धसेवितायै नमः। ॐ श्री हिरण्यगर्भायै नमः। ॐ श्री सर्वमङ्गलमाङ्गल्ये नमः। ॐ श्री सत्यसङ्कल्पायै नमः। ॐ श्री शुभाकरायै नमः। ॐ श्री सुरेन्द्रनियमितायै नमः। ॐ श्री दुर्लभायै नमः। ॐ श्री शुभमङ्गलायै नमः। ॐ श्री व्योममध्यस्थायै नमः। ॐ श्री वसुमत्यै नमः। ॐ श्री विजयायै नमः। ॐ श्री वागीश्वर्यै नमः। ॐ श्री विश्वरूपायै नमः। ॐ श्री व्योमवारण्यै नमः। ॐ श्री विष्णुवल्लभायै नमः। ॐ श्री विन्ध्यवासिन्यै नमः। ॐ श्री सर्वमङ्गलायै नमः। ॐ श्री सर्वकामप्रदायै नमः। ॐ श्री सुवर्णकमलासनायै नमः। ॐ श्री सुखसौभाग्यसिद्धिदायै नमः। ॐ श्री सर्वाभिलाषपूर्णेच्छायै नमः। ॐ श्री शुद्धये नमः। ॐ श्री सर्वव्यापिने नमः। ॐ श्री सनातनाय नमः। ॐ श्री स्वरूपाय नमः। ॐ श्री स्वर्गाय नमः। ॐ श्री शाश्वत्यै नमः। ॐ श्री सुप्रतिष्ठायै नमः। ॐ श्री सर्वभूतमहेश्वर्यै नमः। ॐ श्री सम्पूर्णायै नमः। ॐ श्री सुरासुरवरप्रदायै नमः। ॐ श्री यशस्कर्यै नमः। ॐ श्री योगमायायै नमः। ॐ श्री योगेश्वरी प्रियायै नमः। ॐ श्री सर्वतोभद्रायै नमः। ॐ श्री सौम्यायै नमः। ॐ महालक्ष्म्यै नमः। ॐ श्री अव्यायै नमः। ॐ श्री अच्युतायै नमः। ॐ श्री अंशुभालिन्यै नमः। ॐ श्री अपर्णायै नमः। ॐ श्री अमृतावहायै नमः। ॐ श्री अनुमत्यै नमः। ॐ श्री आदित्यवर्णायै नमः। ॐ श्री अरुणावत्यै नमः। ॐ श्री कष्टगम्यायै नमः। ॐ श्री कलङ्करहितायै नमः। ॐ श्री कलावत्यै नमः। ॐ श्री कामधेन्वे नमः। ॐ श्री गम्भीरायै नमः। ॐ श्री गरुडासनायै नमः। ॐ श्री जगत्प्रियायै नमः। ॐ श्री धनेश्वर्यै नमः। ॐ श्री घोरदुर्गतिनाशिन्यै नमः। ॐ श्री दैत्यदानवमर्दिन्यै नमः। ॐ श्री खगवाहनायै नमः। ॐ श्री जगत्प्रियायै नमः। ॐ श्री दारिद्र्यदुःखशमन्यै नमः। ॐ श्री त्रिगुणायै नमः। ॐ श्री त्रैलोक्यसुन्दर्यै नमः। ॐ श्री त्रैलोक्यहोह्यै नमः। ॐ श्री दयामत्यै नमः। ॐ श्री धर्मकामार्थमोक्षदायै नमः। ॐ श्री धनदायै नमः। ॐ श्री धनलक्ष्मीनायै नमः। ॐ श्री पावनायै नमः। ॐ श्री प्राणदायै नमः। ॐ श्री पद्मायै नमः। ॐ श्री प्रकृत्यै नमः। ॐ श्री परमानन्दरूपिण्यै नमः। ॐ श्री पावन्यै नमः। ॐ श्री प्रत्यक्षलक्ष्म्यै नमः। ॐ श्री पद्ममालाविभूषितायै नमः। ॐ श्री ब्रह्माण्डवासिन्यै नमः। ॐ श्री भक्तवत्सलायै नमः। ॐ श्री भयनाशनायै नमः। ॐ श्री नित्यशुद्धायै नमः। ॐ श्री निरामयायै नमः। ॐ श्री निरञ्जायै नमः। ॐ श्री नित्यपुष्टायै नमः। ॐ श्री ब्रह्मवन्दितायै नमः। ॐ श्री धनुर्लक्ष्म्यै नमः। ॐ श्री पुष्टिकर्यै नमः। ॐ श्री महाविभवभूषणायै नमः। ॐ श्री माधवप्रियायै नमः। ॐ श्री मातृकायै नमः। ॐ श्री वरीश्वरायै नमः। ॐ श्री ब्रह्मसंहितायै नमः। ॐ श्री मधुमत्यै नमः। ॐ श्री मूलप्रकृतये नमः। ॐ श्री भानुमत्यै नमः। ॐ श्री सर्वास्त्रसुधारण्यै नमः। ॐ श्री सुरसुन्दर्यै नमः। ॐ श्री चारुहासिने नमः। ॐ श्री हिमशैलेन्द्रशङ्कायै नमः। ॐ श्री गजेन्द्रवाहनायै नमः। ॐ श्री सर्वागयोनये नमः। ॐ श्री सम्प्रधानेश्वर्यै नमः। ॐ श्री विष्णुवक्षस्थलगतायै नमः। ॐ श्री वास्तुदेवतायै नमः। ॐ श्री मणिभूषितायै नमः। ॐ श्री रसनाप्राणदायित्यै नमः। ॐ श्री तेजोलक्ष्म्यै नमः। ॐ श्री सुखोदयाय नमः। ॐ श्री सौम्यरूपायै नमः। ॐ श्री सर्वार्थसाधनकर्यै नमः। ॐ श्री सम्पूर्ण। सकलमण्डलाय नमः। ॐ श्री शङ्खवृद्धासनस्थिताय नमः। ॐ श्री सिद्धसेविताय नमः। ॐ श्री हिरण्यगर्भाय नमः। ॐ श्री सर्वमङ्गलमाङ्गल्ये नमः। ॐ श्री सत्यसङ्कल्पाय नमः। ॐ श्री शुभाकराय नमः। ॐ श्री सुरेन्द्रनियमिताय नमः। ॐ श्री दुर्लभाय नमः। ॐ श्री शुभमङ्गलाय नमः। ॐ श्री व्योममध्यस्थाय नमः। ॐ श्री वसुमत्यै नमः। ॐ श्री विजयाय नमः। ॐ श्री वागीश्वर्यै नमः। ॐ श्री विश्वरूपाय नमः। ॐ श्री व्योमवारण्यै नमः। ॐ श्री विष्णुवल्लभाय नमः। ॐ श्री विन्ध्यवासिन्यै नमः। ॐ श्री सर्वमङ्गलाय नमः। ॐ श्री सर्वकामप्रदाय नमः। ॐ श्री सुवर्णकमलासनाय नमः। ॐ श्री सुखसौभाग्यसिद्धिदाय नमः। ॐ श्री सर्वाभिलाषपूर्णेच्छाय नमः। ॐ श्री शुद्धये नमः। ॐ श्री सर्वव्यापिने नमः। ॐ श्री सनातनाय नमः। ॐ श्री स्वरूपाय नमः। ॐ श्री स्वर्गाय नमः। ॐ श्री शाश्वत्यै नमः। ॐ श्री सुप्रतिष्ठाय नमः। ॐ श्री सर्वभूतमहेश्वर्यै नमः। ॐ श्री सम्पूर्णाय नमः। ॐ श्री सुरासुरवरप्रदाय नमः। ॐ श्री यशस्कर्ये नमः। ॐ श्री योगमायाय नमः। ॐ श्री योगेश्वरी प्रियाय नमः। ॐ श्री सर्वतोभद्राय नमः। ॐ श्री सौम्याय नमः।